ओं नमो वेंकटेशाय। आध्यात्मिक विशेषणां कृते स्वागतम्। आदौ प्रधानांशाः। तिरुमल क्षेत्रे भक्तानां महान् सम्मर्दः। भक्तानां सौकर्य परिकल्पने देवस्थानोद्योगिनः। मे 25 दिनांकतः श्री गोविंदराजस्वामिनः ब्रह्मोत्सवः। आगमोक्त विधानेन आलयस्य परिशुद्धिः। इंद्रपुरी ग्रामे श्री वरदराजस्वामिनः वार्षिकोत्सवः। सूर्यप्रभा वाहने भगवतः रमणीय विहारः। श्रीविल्लिपुत्तूरु क्षेत्रे आलयस्य महासंप्रोक्षणम्। गोदादेव्याः सन्निधौ राजगोपुरस्य पुनरुद्धरणम्। तिरुमल क्षेत्रे ग्रीष्म विराम कारणात् भक्तानां महान् सम्मर्दः दृश्यते। विविध स्थानेभ्यः समागताः भक्ताः सर्वत्र अत्र दृश्यन्ते। एतेषां सौकर्यार्थं तिरुमल तिरुपति देवस्थानस्य अधिकारिभिः अहर्निशं प्रयासः क्रियते। तिरुमल तिरुपति देवस्थानस्य ईओ डॉक्टर सांबशिवराव, तिरुमल जयिवो श्री के श्रीनिवासराजवर्यः पर्यवेक्षणम् अकुर्वन् भक्तेभ्यः अपेक्षित सौकर्य विधानादिकं कल्पितवन्तः। तिरुमल क्षेत्रे भक्तानां सम्मर्दः महान् वर्धितः। किलोमीटर त्रयपर्यन्तं भक्तानां पंक्तिः दृश्यते। तिरुमल तिरुपति देवस्थानस्य उद्योगाधिकारिणः तथैव सेवकाः निरन्तर सेवारताः वर्तन्ते। सार्ध 200 भगवत् सेवकाः अस्मिन् सन्दर्भे भक्तानां सेवार्थं समागताः वर्तन्ते। सर्वत्र अल्पाहारस्य पेयजलस्य च व्यवस्था परिकल्पिता वर्तते। नारायणगिरि उद्यानवने अपि भक्तानां महान् सम्मर्दः दृश्यते। अपूर्वतया भक्ताः समागत्य तिरुमल क्षेत्रे भगवतः दर्शनं प्राप्तवन्तः सन्ति। भक्तानां दर्शन व्यवस्थां परिकल्पयितुं विविध बृन्दैः तिरुमल तिरुपति देवस्थानस्य अधिकारिणः कार्यं निर्वर्तयन्ति। शनिवासरे सर्वत्र भक्तानां महान् सम्मर्दः दृष्टः वर्तते। ग्रीष्मकालेपि भक्ताः समागत्य भगवद्दर्शनार्थम् अत्र उपस्थिताः वर्तन्ते। आगतानां भक्तानां सौकर्यार्थं सदा सर्वदा तिरुमल तिरुपति देवस्थानेन विशेष प्रयासः क्रियते। पेयजलस्य अल्पाहारस्य च व्यवस्था क्रियमाणा वर्तते। आगताः भक्ताः यथाशीघ्रं भगवतः दर्शनं प्राप्नुयुः तथा आलयस्य बहिः अन्तश्च पर्यवेक्षणं प्रचलति। भक्तानां सौकर्यार्थं विशेष पंक्तिः परिकल्पिता वर्तते। पादमार्गेणापि सहस्रशः भक्ताः तिरुमल क्षेत्रं समागच्छन्ति, भगवतः दर्शनं प्राप्नुवन्ति। भक्तानां दर्शनस्य व्यवस्था विषये तिरुमल तिरुपति देवस्थानस्य अधिकारिणः प्रतिक्षणं निरीक्षणं कुर्वन्तः सन्ति। शुक्र शनि भानुवासरेषु 24 घण्टासु अपि भक्तानां सौकर्यार्थं तिरुमल तिरुपति देवस्थानस्य विविध सेवा विभागाः कार्यं कुर्वन्ति। अस्मिन् सन्दर्भे शनिवासरे प्रातः काले तिरुमल क्षेत्रे सर्वत्र भक्तजनाः व्यापृताः आसन्। ग्रीष्म विरामस्य समाप्तिं तथैव सप्ताहान्तं च पुरस्कृत्य तिरुमल क्षेत्रं प्रति सहस्रशः भक्ताः समागताः। वैकुण्ठं क्यू काम्प्लेक्स कंपार्टमेंट सर्वत्रापि भक्ताः पूर्णाः वर्तन्ते। तिरुमल तिरुपति देवस्थानस्य ईओ डॉक्टर सांबशिवराव, तिरुमल जयिवो श्री के श्रीनिवासराजु विविध अधिकारिभिः सह पर्यवेक्षणम् अकुर्वन्। अस्मिन् सन्दर्भे ईओ सांबशिवराव वर्यः भक्तानुद्दिश्य भाषणम् अकरोत्। तथैव के श्रीनिवासराजवर्यः श्री वेंकटेश्वर भक्तिवाहिन्या सह भाषणम् अकरोत्। ओं नमो वेंकटेशाय। ఊహించినట్లుగానే వేసవి రద్దీ తీవ్ర స్థాయిలో ఉన్నది. మనకు గురువారం నుంచి కూడా తిరుమలకు భక్తుల రాక విశేషంగా పెరిగింది. నిన్న 73,000 మందికి పైబడి దర్శనం చేయించినప్పటికీ కూడా ఈరోజు అనూహ్యంగా శనివారం కావడము, ఆంధ్రప్రదేశ్లో ఎంసెట్ ఫలితాలు, అదేవిధంగా 10వ తరగతి పరీక్షా ఫలితాలు రావడము, అందువల్ల కుటుంబ సభ్యులందరూ కూడా తిరుమలకు చేరుకోవడం ఆనవాయితీ. ఇంత రద్దీని దృష్టిలో ఉంచుకొని తక్కువ సమయంలోనే వీఐపీ బ్రేక్ దర్శనాలను పూర్తి చేయడం జరిగింది. తదుపరి కంటిన్యూస్ గా సామాన్య భక్తులకు దర్శనం కల్పిస్తున్నాము. నడకదారిలో వచ్చే భక్తులు కూడా నిన్నటికన్నా కూడా మార్నింగ్ 8 గంటలకే 4,000 మంది అదనంగా వచ్చి ఉన్నారు. సర్వదర్శనం భక్తులు కూడా మనకు కంపార్ట్మెంట్ నిండడంతో పాటు
కిలోమీటర్కి పైబడి క్యూ లైన్లో వేచి ఉన్నారు. అందరము సీనియర్ అధికారులందరూ కూడా వివిధ పాయింట్లలో పర్యవేక్షణ చేస్తూ ఎక్కడ కూడా గ్యాప్ రాకుండా ఇప్పుడు మీరు ఇక్కడ మాడా వీధిలో కూడా చూడవచ్చు. కళ్యాణం సంబంధించినటువంటి గృహస్థులు ఒక క్యూ లైన్లో వెళ్తూ ఉంటే దర్శనానికి సంబంధించి ఆ క్యూ లైన్ వేస్ట్ అవుతుంది కాబట్టి దాన్ని దృష్టిలో పెట్టుకుని అడహాక్ లైన్లో మనము సుమారు 2500 మందికి తక్కువ కాకుండా అదే సమయంలో భక్తులను దర్శనానికి పంపించడానికి ఏర్పాట్లు చేశాము. చక్కగా నడుస్తున్నది. ఈ విధంగా రాత్రి మన ఏకాంత సేవ అయ్యేంత వరకు కూడా ఇదే విధంగా నిర్విరామంగా ఆఫీసర్లు, సిబ్బంది, అన్ని విభాగాల వారు కూడా కలిసి పనిచేయాలనే దృఢ సంకల్పంతో ముందుకెళ్తున్నాము. ఈరోజు కూడా 85,000 మందికి తక్కువ కాకుండా దర్శనం చేయించాలని, 90,000 కూడా చేయించే అవకాశాలు ఉన్నాయని చెప్పేసి మనకు తెలుస్తున్నది. మా వరకు మాత్రము ఫిగర్ ఉన్నది టార్గెట్ కాదు, ఆ విధంగా సాధ్యపడదు. మనకున్నటువంటి సాధ్యాసాధ్యాలు ఏమిటంటే మనకు ఒక్క నిమిషం కూడా వృధా కాకుండా ఉండడము, ఎక్కడ క్యూ లైన్లో ఎక్కడున్నా గ్యాప్ అన్నది లేకుండా ఉండడం, అదేవిధంగా ఆ పేరుతో భక్తులకు తీవ్రమైన అసౌకర్యం కలగకుండా, నెట్టివేయడాలు కానీ స్టాంపీడ్ కానీ జరగకుండా చూసుకోవడం, ఈ ప్రాథమికమైన సూత్రాల మీదనే మనం ఆపరేట్ చేస్తాము. తప్పకుండా రాత్రి పగళ్ళు తిరుమల తిరుపతి దేవస్థానం అన్ని విభాగాల అధికారులు కష్టపడడానికి సిద్ధంగా ఉన్నారు. భక్తులు కూడా సంయమనంతో వ్యవహరించాలి. వారికి సౌకర్యాల కల్పనలో కూడా ఎట్టి పరిస్థితుల్లో కూడా వెనకడుగు వేయము. ఎక్కడైనా చిన్న చిన్న లోటుపాట్లు ఉన్నా కూడా వాటిని తక్షణమే సర్దిద్దాం. కానీ భక్తులు ఎవరు అసహనానికి లోను కాకూడదని, ఎండ తీవ్రతను కూడా దృష్టిలో ఉంచుకొని అన్నిటికీ కాస్త వాళ్ళు ప్రిపేర్ అయి ఉండాలి, సన్నద్ధమై ఉండాలని కూడా భక్తులకు తెలియజేసుకుంటున్నారు. अस्मिन् कार्यक्रमे अडिशनल सीवी एंड एसओ श्री शिवकुमार रेड्डी, आलयस्य इन्चार्ज डेप्यूटी ईओ श्री वेणुगोपाल, रिसेप्शन डेप्यूटी ईओ श्री कोदंड रामाराव, श्रीमती झांसी, श्री हरेन्द्रनाथ, आरोग्य शाखायाः अधिकारिणी डॉक्टर शर्मिष्ठा, पीआरओ डॉक्टर टी रवि तत्प्रभृतयः उपस्थिताः आसन्. तिरुपतिस्थ श्री गोविन्दराजस्वामिनः आलये अस्य मासस्य 25 दिनाङ्कतः वार्षिक ब्रह्मोत्सवः रमणीयतया भविष्यति. अस्मिन् सन्दर्भे शनिवासरे प्रातःकाले भगवतः सन्निधौ कोइल आಳ್वार तिरुमञ्जनम् इति नाम्ना आलयशुद्धिं सम्पादितवन्तः. अस्मिन् सन्दर्भे प्रधानालयेन सह पार्थसारथी देवालयस्य अपि शुद्धिं सम्पादितवन्तः. कल्याण वेंकटेश्वर स्वामिनः श्री पुण्डरीकवल्ली देव्याः भाष्यकाराणां मण्डपे च शुद्धिकार्यक्रमं निर्वर्तितवन्तः. अस्मिन् कार्यक्रमे आलयस्य डेप्यूटी ईओ श्री चन्द्रशेखर पिळ्ळै तदितर अधिकारिणः अर्चकाः भागमगृह्णन्. चित्तूर जनपदस्य इंद्रपुरी ग्रामे श्री वरदराजस्वामिनः सूर्यप्रभा वाहन सेवा प्रवृत्ता. श्रीदेवी भूदेवी सहित वरदराजस्वामिनः वार्षिकोत्सवस्याङ्गतया शनिवासरे प्रातःकाले सूर्यप्रभा वाहन सेवां निर्वहन्. श्रीमन्नारायणालङ्कारे भगवतः दर्शनम् अभवत्. अस्मिन् कार्यक्रमे ग्रामीणाः सोत्साहं भागमगृह्णन्. आदिपुरुषाखिलान्तरङ्गा आदिपुरुषाखिलान्तरङ्गा भूदेवतारमण भोगेन्द्रसेयना आदिपुरुष अखिलान्तरङ्गा भूदेवतारमण भोगेन्द्रसेयना आदिपुरुष अखिलान्तरङ्गा अखिलान्तरङ्गा कड़प जनपदस्य चापाडु ग्रामे विद्यमाने श्री कोदण्डरामस्वामिनः आलयस्य ध्वजशिखर कलश पुनः प्रतिष्ठापना कार्यक्रमः प्रवृत्तः. अस्मिन् सन्दर्भे नूतनतया विनिर्मिते श्रीरामलक्ष्मण आञ्जनेयस्वामिनां विग्रहाणां प्रतिष्ठापनोऽपि अकुर्वन्. ततः परं सीतारामस्य कल्याणोत्सवः रमणीयतया प्रवृत्तः. भक्ताः कल्याणोत्सवे सोत्साहः
जुलै 14 दिनाङ्कतः 15 दिनाङ्कपर्यन्तं गोदावरी नद्याः पुष्करोत्सवः महता वैभवेन भविष्यति। निजामाबाद जनपदस्य विविध स्थानेषु पुष्करस्य सिद्धताः प्रचलन्ति। अस्मिन् सन्दर्भे जनपदस्य देवादाय शाखायाः सहायक कमिश्नर श्री टी सोमय्यवर्यः गोदावरी परिवाहक प्रान्तस्य विविध देवालयेषु विद्यमानानाम् अर्चकानां सह समीक्षाम् अकरोत्। निजामाबाद जनपदस्य विविध स्थानेषु 11 प्रान्तेषु 18 पुष्कर घाट निर्माणं कुर्वन्तः सन्ति। अस्मिन् सन्दर्भे प्रतिस्थानेषु 20 पुरोहिताः भविष्यन्ति इति अस्मिन् सन्दर्भे सोमय्यवर्यः अवोचत्। करींनगर समीपे विद्यमाने श्री महाशक्त्याः आलये वार्षिकोत्सवः दिनत्रयं यावत् प्रवृत्तः। अस्मिन् कार्यक्रमे हम्पीपीठस्य श्री विद्यारण्य भारती महास्वामिनः उपस्थिताः आसन्। अस्मिन् सन्दर्भे कुङ्कुमपूजादि कार्यक्रमान् अकुर्वन्। श्रीकाकुळं जनपदस्य टेक्कली मण्डलस्य राविवलस मध्ये विद्यमाने श्री एण्डल मल्लिकार्जुन स्वामिनः आलये वार्षिक कल्याणोत्सवः आकर्षकतया प्रवृत्तः। अस्मिन् सन्दर्भे पार्वती परमेश्वरयोः पुरवीथिका विहारः प्रवृत्तः। सहस्राधिकाः महिलाः कलशजलेन समागत्य देव्याः अभिषेकम् अकुर्वन्। ततः परं कल्याणोत्सवे भागग्राहिणः आसन्। अनन्तपुरस्य हौसिंग बोर्ड कॉलोनी मध्ये विद्यमाने श्री भक्ताञ्जनेय स्वामिनः आलये 22 पदात्मक भक्ताञ्जनेयस्य विग्रह प्राणप्रतिष्ठापनाम् अकुर्वन्। अस्मिन् सन्दर्भे आलयस्य कुम्भाभिषेकः गोपुर कलश प्रतिष्ठा कार्यक्रमः प्रवृत्तः। उडुपीमठस्य पेजावर श्रीपीठाधिपतीनां पर्यवेक्षणे अयं कार्यक्रमः प्रवृत्तः। ततः परं लोककल्याणार्थं होमादिकं च निर्वर्तितवन्तः। रंगारेड्डी जनपदस्य राजेन्द्रनगर समीपे विद्यमाने मंचिरेवला ग्रामे पुरातने श्री वेणुगोपालस्वामिनः आलये वार्षिकोत्सवः प्रचलति। उत्सवस्य सन्दर्भे रुक्मिणी सत्यभामा सहितं श्री वेणुगोपालं कल्याणवेदिकायाम् उपावेश्य कल्याणोत्सवं निर्वहन् रमणीयतया भगवतः अलङ्कारं कृतवन्तः। ततः परम् अर्चकाः कल्याणवेदिकायां मन्त्रपुरस्सरं कल्याणोत्सवं भक्तजनरञ्जकतया निर्वहन्। चित्तूर नगरस्य विविध स्थानेषु विविध धार्मिक आध्यात्मिक कार्यक्रमाः प्रवृत्ताः। चित्तूर नगरस्य गिरिंपेट मध्ये विद्यमाने श्री वेंकटेश्वर स्वामिनः आलये दुर्गम्मदेव्याः आलये च भक्ताः विशेष पूजासु भागमगृह्णन्। सिंहाचलस्य श्री वराह नरसिंह स्वामिनः आलयस्य अनुबन्धालयेषु अन्यतमे श्री वेंकटेश्वर स्वामिनः आलये भगवद्गीतायाः सामूहिक पारायणं निर्वहन्। दिनचतुष्टयं यावत् पारायण कार्यक्रमः सुसम्पन्नः। अस्मिन् सन्दर्भे भगवद्गीतायाः पुरवीथिकासु शोभायात्रापि प्रवृत्ता। शोभायात्रायाम् अधिकसंख्याकाः भक्ताः हरिनामस्मरणपूर्वकम् उपस्थिताः आसन्। तमिळुनाडु राज्यस्य श्रीविल्लुपुत्तूरु क्षेत्रे विद्यमाने श्री आण्डाळ् देव्याः आलयस्य महासम्प्रोक्षण कार्यक्रमः प्रवृत्तः। आलयस्य राजगोपुरस्य जीर्णोद्धारणम् अकुर्वन्। अस्मिन् सन्दर्भे यागशालायां विशेष उत्सवादिकं निर्वर्तितवन्तः। अत्र देव्याः अलङ्कारादिकम् अकुर्वन्। पूर्णाहुत्या होमादि कार्यक्रमाः सुसम्पन्नाः। ततः परं 96 कलशैः गोदादेव्याः आलयस्य राजगोपुरस्य महासम्प्रोक्षणं निर्वहन्। अस्मिन् कार्यक्रमे तिरुमल तिरुपति देवस्थानस्य अधिकारिणः वस्त्रसमर्पणम् अकुर्वन्। अधिकसंख्याकाः भक्ताः राजगोपुरस्य अभिषेक कार्यक्रमम् अपश्यन्। कर्नूल नगरस्य श्री वासवी कन्यका परमेश्वरी देव्याः आलये भक्ताः विशेष पूजां निर्वहन्। शुक्रवासरे अत्र देव्याः विशेष पूजां निर्वहन्ति।
देव्याः सन्निधौ दीपान् ज्वालयित्वा विविधस्तोत्रादिकम् अपठितम्। अस्मिन् सन्दर्भे देव्याः स्वर्णालङ्कारः आकर्षकतया आसीत्। तमिळुनाडु राज्यस्य करूर समीपे विद्यमाने कुळितलै श्री महामारियम्मन् आलये वैशाखमास सन्दर्भे विशेषोत्सवाः प्रचलन्ति। अस्मिन् सन्दर्भे देव्याः वाहनसेवाधिकं निर्वर्तितवन्तः। रथस्योपरि देवीम् उपावेश्य पुरवीथिकासु विहारम् अकारयन् ग्रामीणाः महता उत्साहेन उत्सवे भागमगृह्णन्। तमिळुनाडु राज्यस्य धर्मपुरी जनपदस्य श्री शिवसुब्रह्मण्यस्वामिनः आलये नायन्मार् उत्सवाः प्रवृत्ताः। अस्मिन् सन्दर्भे उत्सवमूर्तीनाम् अभिषेकादिकार्यक्रमं निर्वहन्। अस्मिन् सन्दर्भे शिवभक्ताः शिवनामस्मरणपूर्वकम् उपस्थिताः आसन्। तमिळुनाडु राज्यस्य धर्मपुरी नगरे विद्यमाने श्री अक्को मारियम्मन् आलये पुष्पयागमहोत्सवः प्रवृत्तः। देव्यै नित्यकैङ्कर्यादिकं समर्पितवन्तः। ततः परं विविधपुष्पैः देव्याः अलङ्कारं कृत्वा शोभायात्रां निर्वहन्। एतेषु कार्यक्रमेषु भक्ताः भक्तिपूर्वकं भागमगृह्णन्। आध्यात्मिकविशेषाणां समाप्तेः पूर्वं पुनरेकवारं प्रधानांशाः। तिरुमलक्षेत्रे भक्तानां महान् सम्मर्दः। भक्तानां सौकर्यपरिकल्पने देवस्थानोद्योगिनः। मे 25 दिनाङ्कतः श्री गोविन्दराजस्वामिनः ब्रह्मोत्सवः। आगमोक्तविधानेन आलयस्य परिशुद्धिः। इन्द्रपुरी ग्रामे श्री वरदराजस्वामिनः वार्षिकोत्सवः। सूर्यप्रभावाहने भगवतः रमणीयविहारः। श्रीविल्लिपुत्तूरु क्षेत्रे आलयस्य महासंप्रोक्षणम्। गोदादेव्याः सन्निधौ राजगोपुरस्य पुनरुद्धरणम्। आध्यात्मिकविशेषाः एतावता समाप्ताः। अद्य मध्याह्ने प्रसार्यमाणे तेलुगु आध्यात्मिकविशेषे पुनर्मिलामः। ओं नमो वेङ्कटेशाय।